ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे सर्वादौ वयं वर्णे चानित्ये इत्यत्र वार्तिकं यत् पठितं लोहिताल्लिङ्गबाधनं वा तद्वार्तिके तत्र तस्य वार्तिकस्य उदाहरणम् अपि च तद्वार्तिकव्याख्यावसरे व्याख्यात्रा उक्ताः केचन विचाराः तान् च विचारान् वयं दृष्टवन्तः। तत्र लोहितशब्दात् परस्य स्त्रीलिङ्गबोधकप्रत्ययस्य कनाबाधः वा स्यात् इति विगते पाठे अर्थः दृष्टः एव। लोहितिका इति रूपमपि विगते पाठे साधितं। लोहिनिका इति रूपम् अस्माभिः गतपाठे साधितं। व्याख्यागतः विशेषश्च तत्र दृष्टः। तत्र अग्रिमं सूत्रमस्माभिः पठितं रक्ते। तत्र लाक्षादिना रक्ते यः लोहितशब्दः तस्मात् कन् स्यात् इति सूत्रस्य अर्थः दृष्टः। लिङ्गबाधनं वा तद् अत्रापि सम्बध्यते। अतः लोहितिका लोहिनिका वा शाटी इति रूपद्वयम् अत्रापि सम्भवत्येव। ततः तत्र कालाच्च इति सूत्रं पठितं। तत्र अनित्ये वर्णे रक्ते च वर्तमानात् स्वार्थे कन् प्रत्ययः भवति कालशब्दात् इति सूत्रस्य अर्थः पठितः। वर्णे च अनित्ये रक्ते इति अर्थद्वयमपि अत्र अनुवर्तते। ततः कालकं मुखं वैलक्ष्ण्येन कालकः पटः कालिका शाटी इति इमानि रूपाणि तत्र साधितानि। नाम कालकं कालकः कालिका। वैलक्ष्यणं नाम तदेव लज्जया वा असूया वा कस्यचित् मुखं तथा वर्णान्तरं गृहीतवद्भवति यदा तदा अयं प्रयोगः रक्तार्थे अपि भवति। अतः कालकः पटः कालिका शाटी इत्यपि तत्र उक्तमेव। ततः विनयादिभ्यष्ठक् इति सूत्रम् अस्माभिः पठितं। स्वार्थे ठक् इति प्रत्ययः भवति विनयादिगणे पठितेभ्यः शब्देभ्यः। विनयः एव वैनयिकः, समयः एव सामयिकः इति रूपद्वयं तत्र पठितं। ततः तत्र वार्तिकम् एकं नैव गणसूत्रम् एकं पठितम्। उपायाध्रस्वत्वं च। तत्र उपायशब्दात् स्वार्थे ठक् प्रत्ययः भवति। उपायशब्दे यः आ इति अस्ति तस्य ह्रस्वत्वं च भवति। अतः ठकि ह्रस्वत्वे च
औपयिकः इति प्रयोगः अस्माभिः साधितः। स्वार्थे उपायः एव औपयिकः। ततः वाचो व्याहृतार्थायाम् इति अस्माभिः अग्रे सूत्रं पठितम्। संदिष्टार्थायां वाचि विद्यमानात् वाक्शब्दात् स्वार्थे ठक् स्यात् इति सूत्रस्य अर्थः दृष्टः। वाचिकम् इति रूपं तत्र साधितं। सन्देशवाक् वाचिकं भवति इति अमरकोशस्य पङ्क्तिरेव उदाहरणत्वेन अत्र उपस्थापिता ग्रन्थकारेण। ततः तद्युक्तात् कर्मणोन् इति अग्रे सूत्रम् अस्माभिः पठितं। तद्युक्तात् नाम व्याहृतार्थवाग्युक्तात्। तत्र नाम संदिष्टार्थया दूतवाचा यत् प्रयुक्तं कर्म तदविधायिनः कर्मन् शब्दात् स्वार्थे अण् स्यात् इति अर्थः दृष्टः। कर्मैव कार्मणम् इति तत्र रूपं साधितम्। वाचिकं श्रुत्वा क्रियमाणं कर्म इति तस्य अर्थः दृष्टः। उदाहरणं नाम उदाहरणस्य अर्थः दृष्टः। ततः ओषधेरजातौ इति सूत्रं पठितं। स्वार्थे अणप्रत्ययः भवति औषधि इति शब्दात् औषधं पिबति इति। जातिः यदि भवति तर्हि तु न, तर्हि तु ओषधयः क्षेत्रे रूढाः शुण्ठि तत्र शाल्यादिसस्यात्मकाः ये सन्ति ओषधयः ते। ततः प्रज्ञादिभ्यश्च इति सूत्रं पठितं। प्रज्ञादिगणे पठेभ्यः शब्देभ्यः स्वार्थिकः अणप्रत्ययः भवति। प्रज्ञः एव प्राज्ञः इति तत्र उदाहरणं पठितम्। अण्णन्तत्वात् स्त्रियां तत्र ङीप्रत्ययः भवति। अतः प्राज्ञी इति रूपं स्त्रीलिङ्गे भवति। अत्रैव कश्चन विचारः, एका पङ्क्तिः अस्ति व्याख्यायां, सा अग्रे पठनीया वर्तते। गतपाठे तावत् एतावानेव विषयः अस्माभिः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। प्राज्ञ इति प्रजानाति इति प्रज्ञः, इगुपधज्ञाभ्रीकिरः कः, प्रज्ञशब्दात् स्वार्थे अण्, प्राज्ञीति अण्णन्तात् ङीप् इति इमाः पङ्क्तयः गतपाठस्य अन्ते पठिताः। अधुना तावत् अयं पाठः अस्य प्रकरणस्य 12 पाठः सम्पन्नः अभूत्। अधुना तावत् तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे तत्र 13 पाठः भवति आरब्धः। तत्र तदेव प्रज्ञादिभ्यश्च इत्यत्र व्याख्याता अग्रे कथयति। प्रज्ञा अस्य अस्ति इति विग्रहे तु प्रज्ञाशर्धार्चाभ्योऽणः इति णान्तात् टापि प्राज्ञा इति रूपं नाम स्त्रियां तत्र विशेषः उच्यमानः वर्तते। प्रज्ञा अस्य अस्ति इति तर्हि मतुवर्थः इति भाति खलु। अतः तत्र अर्थभेदः अस्ति, विग्रहेण एव ज्ञायते। एवं किल।
अत्र प्रज्ञः एव तत्र प्रज्ञा एव प्राज्ञी इति अर्थः नास्ति। प्रकृतप्रज्ञा अस्य अस्ति, अस्या एवम् अस्य अस्ति इति विग्रहे, परन्तु अस्य अस्ति इति विग्रहे इति कथयति यदि, तर्हि प्रज्ञाश्रितः चाभ्योऽणः इति णान्तात् टापि टापि इत्यपि कथयन् अस्ति। सम्यक्। तर्हि प्राज्ञा, तर्हि विग्रहः एवं न प्रदर्शनीयः। टापः प्रसङ्गः यदि वर्तते तर्हि विग्रहः प्रज्ञा अस्याः अस्ति इति वा तत्र वक्तव्यम्, वा न वा? अथवा सामान्यतया विग्रहः कृतः, परन्तु यदा सामान्यतया विग्रहः कथं कर्तुं शक्यते? यदि स्त्री काचित् विवक्षिता अस्ति तर्हि तत्र विग्रहे अपि अस्माभिः स्त्रीलिङ्गत्वेन एव विग्रहः प्रदर्शनीयः खलु। प्रज्ञा अस्याः अस्ति, अस्याः अस्ति इति विवक्षितं चेत् अस्यास्ति इति वक्तुं न शक्यते। तत्र सवर्णदीर्घस्य प्रवृत्तिः न भवति खलु। अस्यास् अस्ति, सस्य रुत्वं यत्वं शाकल्यलोपः, अस्या अस्ति इति वा वक्तव्यम्, अस्याः अस्ति इति वा वक्तव्यम् इति मम भाति। अस्तु, यद्यपि तदस्यास्त्यस्मिन्निति मतुः, तदस्य अस्ति अस्मिन्निति मतुः, तदस्यास्त्यस्मिन्निति मतुः, तत्र तद् अस्य इति उच्यते, परन्तु सः तु सामान्येन निर्देशः वर्तते। अस्य इति उक्त्वा तत्र पुंलिङ्गे अथवा नपुंसकलिङ्गे एव उदाहरणानि सम्भवन्ति इति तु नास्ति, स्त्रियामपि उदाहरणानि भवन्ति खलु। अतः एवमत्र किञ्चित् वक्तव्यम्, अथवा इदं सामान्यमेव विग्रहे सामान्यतया नपुंसकत्वं प्रयुक्तं, यतः नपुंसकलिङ्गे अपि इदम् इत्यस्य अस्य इत्येव रूपं भवति खलु। एवं किल, नपुंसकत्वं प्रयुक्तं तच्च तेन स्त्रीत्वस्यापि विवक्षा कर्तुं शक्यते इति चेत् सः भिन्नः विषयः, परन्तु तथा सङ्गतिः तु चिन्तनीया। अतः प्रज्ञा अस्याः अस्ति इत्येव युक्तं वक्तुम् इति एतावान् विशेषः प्रज्ञादिभ्यश्च इति सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अत्र वार्तिकं नास्ति, मया गतपाठे पठितम्। अत्र गतपाठस्य अन्ते मया तद् भ्रमवशात् उक्तम् अभूत् यत् अस्मिन् सूत्रे वार्तिकानि ग्रन्थे वर्तन्ते न। अत्र तु तदेव प्राज्ञः, प्राज्ञी, दैवतः, बान्धवः एतानि उदाहरणान्येव सन्ति। अग्रे सूत्रमत्र वर्तते, तच्च सूत्रम् इत्थं वर्तते, मृदस्तिकम् इति। तत्र मृदः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तिकन् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अत्र अनुवर्तते। व्याख्याता कथयति, मृदशब्दात् स्वार्थे तिकन् इत्यर्थः। मृद्शब्दः यः वर्तते तस्मात् स्वार्थे तिकन् इति प्रत्ययो भवति इति। समीचीनं। मृद् तिकन्, तिकनः तिका इति अवशिष्यते। तर्हि मृदेव मृत्तिका, मृद् इत्यस्मात् शब्दात् तिकन् इति प्रत्ययः भवति। मृद्तिका, मृद्तिक इत्यवस्थायां
खरिच इत्यनेन सूत्रेण दकारस्य तकारः लभ्यते। खरिपरे झलाञ्चरः स्युः। एवं खलु। मृत्तिका एवं खलु। इति रूपं सिद्धं भवति। एतावानेव विशेषः अत्र चर्चितः वर्तते। तत्त्वबोधिनीकारः कथयति पश्यन्तु। प्रत्ययस्थातकात् इत्येव सिद्धे इकारोच्चारणं प्रक्रियालाघवार्थं टापः लुक्यपि श्रवणार्थं च पञ्चभिर्मृत्तिकाभिः क्रीतः पञ्चमृत्तिकः पटः इति। पञ्चमृत्तिकः इत्यादिषु इकारः अपेक्षितः। तदर्थम् अत्र तिकन् पठितः। अन्यथा तकन् इति पठति स्म चेदपि प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण इत्थं भवितुम् अर्हति स्म। तत्त्वबोधिनीकारेण तत्र उक्तम्। अस्माकं व्याख्याता तु अत्र किमपि न उक्तवान्। अस्तु, उद्ग्रन्थस्थः विषयः किञ्चित् अस्माभिः श्रुतः अवगम्यते चेत् उत्तमम्, अन्यथा त्यक्तुमपि शक्यते, क्लेशो नास्ति। नाम तिकनी इकारस्य प्रयोजनम् अस्ति बहुव्रीहौ। तत्र बहुव्रीहौ न पञ्चमृत्तिकः, पञ्चभिः मृत्तिकाभिः क्रीतः इत्यत्र। अस्तु, अग्रे सूत्रं वर्तते सस्नौ प्रशंसायाम् इति। सस्नौ प्रथमात् द्विवचनान्तं, प्रशंसायाम् इति सप्तम्याः एकवचनान्तम्। सश्च स्नश्च सस्नौ एवम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति। सम्यक्। ततः प्रकृते मृदस्तिकन् इत्यस्मात् सूत्रात् मृदः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अत्र अनुवर्तन्ते। कोऽर्थः? व्याख्याता कथयति। प्रशस्तायां मृदि या मृद् प्रशंसार्हा भवति, उत्तमा मृद् अस्ति। अत्र यत्किमपि उप्यते चेदपि तत् सम्यक्तया वृद्धिं प्राप्नोति, उत्तमतया सस्यानि धान्यादिकानि च लभ्यन्ते। प्रशस्तायां मृदि वर्तमानात् मृच्छब्दात् स्वार्थे सः स्नः एतौ प्रत्ययौ स्तः। एवं किल। तर्हि तत्र उदाहरणं, नाम स इति एकः प्रत्ययः प्रकृते वर्तते, क्षन्तव्यः, स्न इति अपरश्च प्रत्ययः वर्तते। अतः तदेव तत्र कथयन्नस्ति रूपकोपवादः मूले। व्याख्याता कथयति प्रशंसायां रूपक् इति विहितस्य इत्यर्थः। प्रशंसायां रूपक् इति पठितः खलु, तर्हि प्रकृतेपि प्रशंसार्थः मृदः विवक्षितः, परन्तु मृद् शब्दात् रूपक् न भवति। स अपि च स्न इत्येतौ प्रत्ययौ भवतः, अन्यथा मृद्रूपम् इति रूपं स्यात्। तर्हि तदेव मूले उदाहरणद्वयं दत्तं। प्रशस्ता मृद्, मृत्सा, मृत्स्ना। सा तदेव मृद् स, मृद् चर्त्वं विधाय मृत्स अदन्तत्वं लभ्यते। ततः टाप् मृत्सा हल्ङ्यादिना सोर्लोपे सति मृत्सा इति रूपं सिद्धं भवति। एवमेव स्न प्रत्ययपक्षे मृत्स्ना, मृद् स्न चर्त्वं मृत् स्न टाप् मृत्स्ना हल्ङ्यादि कार्यं विधाय
मृत्स्ना इति रूपं सिद्धं भवति। समीचीनम्। व्याख्याता कथयति नित्योऽयमिति मूले पश्यन्तु। उत्तरसूत्रे अन्यतरस्यां ग्रहणात् नित्योऽयम् एवं किल। बफल्पार्थात् छस्कारकादन्यतरस्याम् इति सूत्रम् अचिरेण अस्माभिः पठिष्यते। तत्र अन्यतरस्याम् इति ग्रहणं कृतं। तत्र अन्यतरस्यां नाम तत्र विकल्पार्थस्य उक्तत्वात् प्रकृते अयं तत्र एतौ यौ प्रत्ययौ अथवा एतौ यौ प्रत्ययौ येन सूत्रेण विहितौ तौ इमौ नित्यतया प्रवर्तेते। सस्नौ प्रशंसायाम् इति सूत्रं नित्यतया कार्यं करोति इति भावः। प्रशंसार्थे परन्तु इत्यपि स्मर्तव्यम्। तर्हि प्रशस्ता मृत् इति किं वक्तुं न शक्येत वा इति प्रश्नः जायते। इति चेत् विग्रहकथनं तु सामान्यपरकं। वस्तुतः मृत्सा मृत्स्ना इत्येव प्रयोक्तव्यम् इति भावः। तत्त्वबोधनिकारः किमपि कथयति वा मृत्तिका प्रशस्ता नैव अग्रे अस्माकं व्याख्याता अपि कथयन्नस्ति। किं कथयति वस्तुतस्तु न्यादयः प्राग्गुणः आमामाम् अस्ति बालमनोरमायामेव अधिकं विवरणम् अस्ति पठामः। वस्तुतस्तु न्यादयः प्राग्गुणाः इत्यादि परिगणितेषु अनयोः प्रत्यययोः भाष्यकारेण परिगणनं कृतमस्ति खलु केषाञ्चन प्रत्ययानां। तच्च अस्माभिः पूर्वं पठितं। परिगणनं नाम ते नित्याः एव भवन्ति। कथयति परिगणितेषु अनयोः प्रत्यययोः अनन्तर्भावात् नाम एतौ प्रत्ययौ तत्र नान्तर्भवतः अनन्तर्भावात् अनित्यत्वम् एव अनयोः उचितं मिथ्याहुः नाम अनयोः अनित्यत्वमेव भवति। नित्यतया एतौ न प्रवर्तेते। तर्हि प्रशस्ता मृद् इत्यादीनि अपि वाक्यानि पक्षे नितान्तं सम्भवन्त्येव। एवं खलु व्याख्याता कथयति तत्त्वबोधनिकारः कथयति मृदित्येतावत् उक्ते प्रशस्तत्व अनवगमात् विभाषात्र नानुवर्तते इति सस्नौ इत्ययं विधिर्नित्यः एव उत्तरसूत्रस्थ अन्यतरस्यां ग्रहणात् तु सुतराम् इति भावः नाम अग्रिमसूत्रे अन्यतरस्यां गृहीतम् अतः तत्र नित्यता एव ग्राह्या। परन्तु बालमनोरमाकारेण तु खण्डनम् अथवा अन्येषां मतं तत्र पुरस्कृत्य उक्तम् अनित्यता एव अस्ति। यतः परिगणितेषु प्रत्ययेषु अस्य अन्तर्भावः न भवति इति। अतः मतभेदः अस्मिन् पक्षे भवितुम् अर्हति। अग्रे तु प्रयोगः एव तत्र प्रमाणं भवति। सम्यक्। ततः अग्रे सूत्रम् अग्रिमं वर्तते। सूत्रं च एवं वर्तते बह्वल्पार्थात् छस्कारकादन्यतरस्याम् इति। सूत्रस्य पदपरिचयः सर्वादौ प्राप्तव्यः। बह्वल्पार्थात् इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। शस् इति प्रथमान्तं भवति विधीयमानं। क्षन्तव्य अग्रिमं पदं कारकात् पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति च तत्र
विभक्तिप्रतिरूपकम् अव्ययं भवति, विकल्पार्थद्योतकम्। प्रकृते प्रथमं पदं यद् वर्तते बफल्पार्थात् तस्य विग्रहः द्रष्टव्यः। बहुश्च अल्पश्च बफल्पौ तौ अर्थौ यस्य तद् बह्वल्पार्थं तस्मात् बफल्पार्थात्। सम्यक्। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। अत्र सूत्रार्थः अस्ति ज्ञेयः। व्याख्यातारं पश्यन्तु, सः सूत्रार्थं कथयन् अस्ति। मूले तावत् सामान्यत्वात् अथवा स्पष्टत्वात् सूत्रार्थः नोक्तः, नाम सूत्रेव सूत्रार्थः स्पष्टः अस्ति इति कृत्वा, परन्तु इतोपि स्पष्टतया ज्ञातव्यं वर्तते। कथयति बफल्पार्थात् च एवं बफल्पार्थात् च कारकाविधायिनः शब्दात् स्वार्थे शस् प्रत्ययः वा स्यात् इत्यर्थः। एवं किल। इदं च ग्रहणम् एषः सूत्रार्थे कुतः कुर्वन् अस्ति इति तु द्रष्टव्यम्। बफल्पार्थात् च इति कथयन् अस्ति, अथवा बफर्थात् अल्पार्थात् च इति वा वक्तव्यं तत्र। नाम तत्र बहु अर्थः अस्ति यस्य सः बफर्थः, अल्पः अर्थः अस्ति यस्य सः अल्पार्थः। तर्हि एतादृश बह्वर्थात् अल्पार्थात् च शब्दात्, परन्तु सः बह्वर्थः शब्दः अल्पार्थः शब्दश्च कारकाभिधायी भवेत्, मम कारकत्वं तत्र स्यात्। तादृशशब्दात् स्वार्थे शस् प्रत्ययः भवति, विकल्पेन भवति इति अर्थः। एवं खलु। तत्र उदाहरणं पश्यामः। मूले उक्तं बहूनि ददाति बहुशः, अल्पानि ददाति अल्पशः। यद्यपि व्याख्याता अस्य विषये पश्चात् कथयिष्यति, सः पूर्वं वार्तिकं बोधयन् अस्ति, परन्तु सामान्यतया रूपसिद्धिं वयं ग्रन्थक्रमानुसारं कृत्वा एव अग्रे गच्छामः। अग्रे अर्थविषयिणीं चर्चां पुरस्कृत्य एव वयम् अग्रे सरिष्यामः। बहूनि ददाति बहुशः, अर्थात् तदेव बहूनि ददाति इत्येव अर्थः खलु तत्र। अस्मिन् अर्थे बहुशब्दात् शस् प्रत्ययः। प्रकृते शसः यः सकारः तस्य तु इति संज्ञा न भवति, न विभक्तौ तु स्माः इत्येव किल। अतः प्रकृते तदेव सकारस्य सस्य रुत्वविसर्गे सति तत्र बहुशः इति प्रयोगः सिद्धः भवति। तत्र च शस् प्रत्ययान्ताः तदेव तद्धितश्च सर्वविभक्तिः इति नियमानुसारम् अव्ययकोटिं प्रवेशयन्ति शब्दम्। अतः शस् प्रत्ययान्ताः शब्दाः अपि अव्ययभूताः भवन्ति इति। वस्तुतः प्रकृते न विभक्तौ तु स्माः इत्यनेन सकारस्य इति संज्ञायाः निषेधः वक्तुं न शक्यते। कुतः? अयं यः शस् वर्तते तस्य विभक्तिसंज्ञा नास्ति खलु। आम्,
सुगौजस् अमौट् शस् तत्र उक्तः यः शस् तस्य तु विभक्तिसंज्ञा अस्ति एव। सुपः एवं खलु, परन्तु प्रकृते तु विभक्तिसंज्ञा नास्ति। तर्हि प्रकृते इतसंज्ञायाः कथं रक्षणं भवेत्? यतोहि सकारस्तु अपेक्षितः, अन्यथा बहुशः इति ततः अव्ययत्वं यदि अस्य ततः सूक्तौ तस्य अमादेशः, यतः अव्ययानां सामान्येन नपुंसकत्वं भवति खलु। अमादेशे सति तस्य तद्रेव नाम प्रकृते हल् नैव अव्ययादाप्सुकः इत्यनेन लोपः जातश्चेदपि अमादेशः भवतु वा न वा किमपि नावशिष्यते, बहुशः इत्येव रूपं लप्स्यते विसर्गरहितं, परन्तु तत्तु अनिष्टं। विसर्गसहितमेव रूपम् अत्र अपेक्षितं, बहुशः इति। तर्हि कथं प्रकृते सकारस्य इतसंज्ञा न भवेत् इति चेत् उच्चारणसामर्थ्यात् इत्येव वक्तव्यम्। व्याख्यात्रा अत्र किं वक्ष्यते वा इति द्रष्टव्यं। यथा ऐ अव आय आव इत्यादिषु उच्चारणसामर्थ्यात् यकारस्य वकारस्य वा इतसंज्ञा न भवति इत्युच्यते खलु। तद्वत् प्रकृते अपि कथमुच्यते इति चेत् उपदेशे अन्त्यस्य विद्यमानस्य इतसंज्ञा तदैव यदि तत्र किमपि प्रयोजनं भवति इतसंज्ञायाः। सूत्रकारः निरर्थकतया इतसंज्ञां न करोति वा न वा? तस्य इतसंज्ञा निरर्थिका न भवति। यत्र इतसंज्ञा करणे अथवा इतसंज्ञायाः अनन्तरम् अथवा इतसंज्ञया यत्किमपि प्रयोजनं न दृश्यते तर्हि सः वर्णः तस्य अपेक्षितः इत्येव तत्र चिन्तनीयम्। इतसंज्ञा अपि नापेक्षिता, सः वर्णः अपि नापेक्षितः, तर्हि तं वर्णं पठेत् कुतः पठेत् सः? वृथा गौरवं कुर्यात् वा अर्धमात्रालाघवस्य इति चेत् न। उच्चारणं कृतवान्, उच्चारणसामर्थ्यात् नाम तत्र पठितवान् एतं सकारम्, अतः तस्य पाठसामर्थ्यादेव प्रकृते हलन्त्यम् इत्यस्य प्रवृत्तिः नैव भवति इति। सम्यक्। अतः बहुशः इति रूपं सिद्धं भवति। अल्पानि ददाति, मूलोक्तं खलु अल्पानि ददाति। ददाति इति गतस्य उदाहरणं वाक्यस्य या क्रिया वर्तते ददाति तस्याः अल्पानि ददाति अल्पशः इत्यत्रापि अध्याहृत्य योजनं कर्तव्यम्। अल्पानि ददाति अल्पशः, समीचीनम्। ततः इदम् उदाहरणत्वेन दृष्टं। तद् अल्पानि बहूनि इति अनयोः द्वयोः अपि ददाति इति क्रियया ज्ञायते कर्मकारकत्वं वर्तते वा न वा? बहूनि ददाति, बहु इति शब्दः तत्र कर्मकारकत्वेन वर्तते। अल्पानि ददाति, अल्पानि इत्यपि कर्मकारकत्वेन तत्र द्वितीयां विभक्तिं प्राप्तवद् वर्तते तत्पदं। वस्तुतः मूलशब्दः द्वितीयां विभक्तिं प्राप्नोति, न तु पदम्, अर्थात् तत्र द्वितीया विभक्तिः भवति इति भावः। समीचीनम्। अत्र वार्तिकं वर्तते। मूले पश्यन्तु, व्याख्याता इङ्गितं करोति बफल्पार्थादिति मूले पश्यामः। तत्र मूले उच्यते बफल्पार्थाच्छस् नैव बफल्पार्थान् मङ्गलामङ्गलवचनम् इत्यस्ति। बफल्पार्थात् इत्यस्य वयम् अर्थं जानीमः, सूत्रे विग्रहः कृतः एव।
मङ्गलामङ्गलवचनं मङ्गलं च अमङ्गलं च मङ्गलामङ्गले तयोः वचनं मङ्गलामङ्गलवचनं। तत्र कः वार्तिकस्य अर्थः? व्याख्याता कथयति वार्तिकमिदं मङ्गलामङ्गले गम्ये एव अयं शस् इत्यर्थः। एवं किल, नाम अधिकार्थवाचकाः सन्ति ये शब्दाः, तेभ्यः शब्देभ्यः तत्र अयं शस् प्रत्ययः तदा एव यदा मङ्गलार्थः गम्यमानः भवति। अल्पार्थकाश्च ये सन्ति शब्दाः, तेभ्यः शब्देभ्यः अयं शस् प्रत्ययः कारकभूतेभ्यः, अधिकार्थेऽपि कारकत्वं तु अपेक्षितमेव। तदा नाम अल्पार्थवाचकेभ्यः तदा एव अयं शस् प्रत्ययः भवति यदा अमङ्गलार्थः गम्यमानः भवति। तावदेव। एतत् स्थितिं विहाय अन्यार्थः यदि कोऽपि तत्र वर्तते तर्हि अयं प्रत्ययः न भवत्येव। एवं तर्हि वार्तिकं नाम यानि उदाहरणानि अस्य सूत्रस्य सेत्स्यन्ति तेषाम् उदाहरणानाम् अर्थविशेषं कथयति यद्वार्तिकं तद्वार्तिकं पुरस्कृत्य एवं खलु प्रकृते अर्थविवेचनसहितम् अधुना उदाहरणचर्चां कुर्वन्नस्ति व्याख्याता। कथयति बहूनि ददाति इति अनिष्टेष्विति मूलेऽपि अस्ति एव। परं नैव, इतः अग्रे तु प्रत्युदाहरणचर्चा कृता। अस्तु अस्तु अस्तु, उदाहरणानि तु न स्पृष्टान्येव केन व्याख्यात्रा, नाम तत्र विशेषः नास्ति, सामान्यः एव वर्तते विषयः, अतः अध्येतारः साधयिष्यन्ति। प्रत्युदाहरणे एव आदाय साक्षात् चर्चा क्रियमाणा वर्तते व्याख्यात्रा। एवं किल। एवं तर्हि तत्र उदाहरणयोः तु अर्थः दृष्टः, नाम बहूनि ददाति, बहुशः ददाति, अर्थात् तत्र मङ्गलार्थः गम्यमानः स्यात्, कल्याणार्थः। अल्पानि ददाति, अर्थात् तत्र अमङ्गलार्थः वर्तते, अकल्याणार्थः वर्तते इति भावः। कथयति अग्रे नेह बहूनि ददाति अनिष्टेषु। एवं खलु। कथयति भयादिनिमित्तेषु इत्यर्थः। एवं खलु, नाम अस्य बहु दानेन अनिष्टता वर्तते। अतिरिक्तं किमपि दास्यति चेत् अस्माकम् अमङ्गलम् अस्ति, नापेक्षितं, मङ्गलार्थः नास्ति। अतः बहूनि ददाति अनिष्टेषु इत्येव वक्तव्यं। बहुशः ददाति अनिष्टेषु इति वक्तुं न शक्यते। अनिष्टेषु इति पदनिवेशेन प्रकृते ज्ञायते यत् मङ्गलार्थः नास्ति। अग्रे कथयति अल्पं ददाति अभ्युदयिकेषु। मूले पश्यन्तु, अल्पं ददाति अभ्युदयिकेषु, अत्र विपरीतं जातम्। अल्पं ददाति परन्तु अत्र कल्याणार्थः वर्तते। अभ्युदयं नाम कल्याणम्, अतः तत्र अल्पशः ददाति अभ्युदयिकेषु इति वक्तुं न शक्नुमः। तदेव कथयति अग्रे अभ्युदयः श्रेयः अर्थात् कल्याणं, तत्प्रयोजनकेषु इष्टापूर्तेषु इत्यर्थः।
कल्याणं यद् वर्तते तस्य सम्प्राप्त्यर्थं तत्र इष्टस्य अपूर्तेषु, इष्टस्य अपूर्तिः तत्र भविष्यति यदि अल्पं दास्यति। नाम तत्र मङ्गलार्थः विवक्षितः तथापि अल्पं ददाति इति कृत्वा तत्र विपरीतार्थः समुत्पन्नः इति कृत्वा शस् न भवति इति भावः। सम्यक्। अग्रे कथयति आभ्युदयिकेषु बहुदानं अनिष्टेषु अल्पदानं च मङ्गलम् इति। तदविपरीतदानं तु अमङ्गलम् इति भावः। एवं किल अस्माकं कल्याणं भवतु येन तथा बहु अधिकं दास्यते यदि, अथवा अनिष्टानि अस्माकं प्रवृत्तानि सन्ति तदा अल्पमेव ददाति, किं प्रयोजनं तेन? अतः नैव, परन्तु एषः कथयति मङ्गलमिति कथयति। आभ्युदयिकेषु बहुदानं, कल्याणसमये अधिकदानम्, अनिष्टेषु अल्पदानं च मङ्गलम्। अनिष्टानि यदा प्रवृत्तानि तदा अल्पदानं, तर्हि यद्दानं वर्तते तद्दानं तर्हि कष्टकरं स्यात् अथवा किमपि स्यात्। अन्यथा अनिष्टानि यदा प्रवृत्तानि वर्तन्ते तदा तु अधिकं ददाति यदि किमपि तदा मङ्गलमेव भवति खलु। परन्तु अल्पदानं च मङ्गलमिति कथयन्नस्ति। अर्थात् तद् यद् दीयमानं वर्तते तेन अनिष्टता एव स्यात्, अतः अल्पतया एव ददाति चेदेव अस्माकं मङ्गलम् इति वा अत्र समन्वयनं कर्तव्यम्। नाम विपरीतदानं तु अमङ्गलम् इति भावः। एतद् विपरीतम् आदाय प्रवर्त्यते यदि तर्हि तु अमङ्गलमेव भवति। कथयति अर्थात् भूरिशः ददाति स्तोकशः ददाति नैव, अर्थग्रहणात्। वार्तिकस्य अर्थः सम्पन्नः। अग्रे कथयति अर्थग्रहणात् नाम बहुल्पार्थात्, तत्र अर्थग्रहणं कृतं खलु। भूरिशः ददाति स्तोकशः ददाति इत्याद्यप्युदाहार्यम्। बहुशब्दार्थे भूरिशब्दः प्रयुज्यते। बहुवारान् भुङ्क्ते इत्यादिषु पठितं खलु। भूरिवारान् भुङ्क्ते इत्यादिषु पठितं खलु कृत्वसुज प्रत्ययपठनवेलायां। सम्यक्। स्तोकशः, अल्पार्थे स्तोकशब्दः अपि प्रयुज्यते, अतः स्तोकशः ददाति। तानि अपि उदाहरणानि वर्तन्ते। इतोपि अन्येपि यदि शब्दाः बहुल्पार्थाः वर्तन्ते यदि तेभ्यः शस्प्रत्ययः क्रमशः मङ्गलामङ्गलवचनार्थे गम्यमाने अस्माभिः विधातुं शक्यः इति कश्चन विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते सङ्ख्यैकवचनाच्च वीप्सायाम् इति। एवं खलु। तत्र कथयति सङ्ख्या नाम विग्रहमेव कथयन्नस्ति व्याख्यातात्। तर्हि अत्र कति पदानि इति चेत् सङ्ख्यैकवचनात् इति एकं पदं वर्तते, पञ्चम्यन्तं। च इति अव्ययपदं भवति, वीप्सायाम् इति तु सप्तम्यन्तं भवति। एवं खलु। सङ्ख्यैकवचनात् एतस्य विग्रहं कथयति व्याख्याता। सङ्ख्या च एकवचनं च समाहारद्वन्द्वात् पञ्चमी, अर्थात् सङ्ख्या च एकवचनं च सङ्ख्यैकवचनं समाहारद्वन्द्वः वर्तते, एकत्वमेव भवति, अतः अस्मात् पञ्चमी विभक्तिः तत्र विधीयते। समीचीनम्। अग्रे कथयति एकत्वविशिष्टः अर्थः नैव, अस्तु अग्रे पठिष्यामः। ततः पूर्वम् अन्यत्र तु विग्रहस्य विषयः नास्ति, अन्यानि अखण्डपदानि एव दृश्यन्ते। नैव नाम खण्डपदानि एव दृश्यन्ते, एवं खलु। अथवा अखण्डपदानि इति वक्तव्यं।
नाम असमस्तपदान्येव सन्ति इति भावः। अस्तु, प्रकृते बह्वल्पार्थात् कारकादन्यतरस्याम् इत्यस्मात् सूत्रात् तत्र बह्वल्पार्थात् छस् नैव, बह्वल्पार्थात् इति नानुवर्तते, शस् इति अनुवर्तते, अन्यतरस्याम् इति चानुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः अत्र लभ्यन्ते। ततः सूत्रस्य अर्थः द्रष्टव्यः वर्तते। व्याख्याता तत्र अग्रे कथयन्नस्ति। आदौ तत्तु अस्माभिः पठितमेव, संख्या च एकवचनं च इति समाहारद्वन्द्वात् पञ्चमी। तदनन्तरम् एकत्वविशिष्टः अर्थः उच्यते अनेन इति एकवचनः। एवं किल। एकवचनः इत्यस्य सांख्यैकवचनात् इति पदे अपि उत्तरपदं यद् वर्तते एकवचनं, तत्रापि विग्रहः द्रष्टव्यः। तस्य विग्रहः उच्यमानः वर्तते। एकत्वविशिष्टः अर्थः उच्यते अनेन इति एकवचनः। एकवचनशब्दः यः वर्तते सः एकत्वविशिष्टार्थे प्रयुक्तः वर्तते। उच्यते इति वचनम्, एकस्य वचनम् एकवचनं, षष्ठीतत्पुरुषसमासः भवति अत्र। अतः षष्ठीतत्पुरुषगर्भसमाहारद्वन्द्वसमासः अत्र भवति इति भावः। तत्पुरुषस्य गर्भे तत्पुरुषान्तरं वर्तते इति भावः। यतोहि षष्ठी अपि तत्पुरुषसमासो भवति, समाहारः नैव तथा नास्ति, मया असङ्गतम् उक्तं। सत्यं, तत्पुरुषस्य गर्भे तत्पुरुषः नास्ति, द्वन्द्वस्य गर्भे तत्पुरुषः वर्तते। अस्तु, यतः समाहारद्वन्द्वः खलु आश्रितः। अस्तु, अग्रे कथयति एकत्वविशिष्टस्य अर्थस्य वचनः इति विग्रहः। विग्रहस्य एकवचनम् इत्यस्य विग्रहं कथयन्नस्ति। एकत्वविशिष्टस्य अर्थस्य नाम एकत्वसहितस्य अर्थस्य वचनः तत्र एकवचनः इति भवति। ततः अग्रे सूत्रार्थः अत्र उच्यते। संख्यावाचकात् तदन्यस्मात् च एकत्वविशिष्टवाचकात् कारकाविधायिनः प्रातिपदिकात् वीप्सायां शस्वा इत्यर्थः। एवं खलु, संख्यावाचकं यत् प्रातिपदिकं वर्तते, एवं किल, किमुक्तं? संख्यावाचकात् तदन्यस्मात् एकत्वविशिष्टवाचकात्। नाम संख्यावाचकात् भिन्नः, नाम संख्यावाचकास्तु अत्र गृह्यन्ते एव, तस्मात् भिन्नः कश्चन शब्दः यः एकत्वविशिष्टवाचकः भवति, तद् उदाहरणे स्पष्टीभविष्यति। द्वौ द्वौ ददाति इति संख्यासम्बद्धम् उदाहरणं, माशं माशं ददाति इति एकत्वविशिष्टवाचकत्वस्य उदाहरणम् अग्रे वक्ष्यते। वाचकात् कीदृशात्? कारकाविधायिनः, कारकत्वमपि तस्य स्यात्। कारकाविधायिनः प्रातिपदिकात् वीप्सायां शस्वा इत्यर्थः। वीप्सायां गम्यमानायां शस् इति प्रत्ययो भवति। वीप्साशब्दः अस्माभिः असकृत् पठितः वर्तते तावता। अग्रिमप्रकरणे तु विस्तरेण पठिष्यते, नाम द्विरुक्तप्रकरणे।
एवं खलु। ततः अग्रे कथयति, नाम उदाहरणानि ददाति। अर्थस्तु उक्तः, इदानीम् उदाहरणानि वर्तन्ते। वीप्सार्थः अस्ति इति न विस्मर्तव्यम्। सम्यक्। सामान्येन द्विः यद्वदामः वयं तत्र वीप्सा भवति इति। अस्तु, कथयति सङ्ख्यावाचिनः उदाहरति। आदौ सङ्ख्यावाचिनः उदाहरणं द्रक्ष्यामः, ततः एकत्वविशिष्टवाचिनः उदाहरणं पश्चात् द्रक्ष्यामः। किमुदाहरति? द्वौ ददाति द्विषः, द्वौ ददातीति अग्रे कथयति व्याख्यातः। नित्यवीप्सयोः इति द्विर्वचनं, नित्यवीप्सयोः इति सूत्रं पठिष्यते अग्रे, तेन द्विर्वचनं भवति द्वौ इत्यस्य। द्वौ इति श्रवणेन एव पुल्लिङ्गत्वस्य भानं भवति। अन्यथा स्त्रीलिङ्गे तु द्वे स्यात्, नपुंसकलिङ्गेपि द्वे इत्येव स्यात्। तत् लिङ्गान्तरेपि ग्रहणं कर्तुं शक्यते, क्लेशो नास्ति। अस्तु, कथयति द्विषः इत्यत्र तु न। अस्तु, अग्रे भिन्नः विचारः, मूले पश्यन्तु। द्वौ ददाति इति द्विषः, त्रिवीप्सा वर्तते, अतः द्विशब्दात् प्रकृते शस् प्रत्ययः, द्विशस्। शसः सकारस्य रुत्वविसर्गादिकं भवति। अव्ययम् इदं सम्पद्यते इति कृत्वा अव्ययादाप्सुपः इत्यनेन उत्पन्नः सुपपि लुप्तः भवति। द्विषः एतावदेव अवशिष्यते। एवं खलु। द्वयं ददाति इत्यर्थः। अग्रे कथयति व्याख्याता, द्विषः इत्यत्र तु न। नाम द्विषः ददाति इति कृत्वा पुनः द्विषः इति द्विषस् इति शसन्तात् पुनः शसं कुर्मः इति तु न भवति। कुतः? शसैव वीप्सायाः उक्तत्वात्। शस् प्रत्ययः यः विहितः तेनैव खलु वीप्सा उक्ता भवति अत्र। मानव कथयति अग्रे, तद्धितश्चासर्वविभक्तिः इत्यत्र शस्प्रभृतयः प्राक् समासान्तेभ्यः इति परिगणनात् शसादीनां डाच् पर्यन्तानाम् अव्ययत्वं तदिदम् अव्ययप्रकरणे अस्माभिः स्फुटीकृतम्। अत्र किमपि नूतनं व्याख्येयमिति नास्ति, पङ्क्तिः भवद्भिः अवगता स्यादेव। अग्रे कथयति, एकत्वविशिष्टवाचिनः उदाहरति। इदानीम् एकत्वविशिष्टवाचकस्य उदाहरणम् अग्रे दीयते, उपस्थाप्यते। किं? माशशः इति इत्यस्ति। माशं ददाति, माशशः ददाति, तदेव कथयन्नस्ति अग्रे। माशम् इत्यनन्तरं ददाति शेषः, नाम ददाति इति क्रिया अपि अत्र अध्याहृत्य योजनीयैव इति। सम्यक्। कथयति, माशशब्दः परिमाणविशेषवाची इति। परिमाणविशेषार्थे प्रयुज्यते। प्रकृते भवन्तः क्षेत्रे तत्र ये माषाः उप्यन्ते तेषां माषसस्यानां सम्प्राप्तेः परिपाकानन्तरं यानि बीजानि लभ्यन्ते तेषु बीजेषु एकं बीजम् आदाय आगताय ग्राहकाय ददाति इति तु न भवति। एकमेकं बीजं कोऽपि ददाति वा? मया प्रस्थमिताः माषाः स्वीकर्तव्याः चेत् एकमेकं बीजं ददाति यदि 1 वर्षमेव गमिष्यति इदानीं।
अतः प्रकृते माशशब्दः यः वर्तते सः शब्दः परिमाणविशेषवाचकः वर्तते इति अवधानं कर्तव्यम्। यथा माशं माशं ददाति, किं सुवर्णं, गोल्ड् इति आङ्ग्लभाषया उच्यते खलु। तस्य चेत् माशपरिमितस्यापि तत्र महदेव मूल्यं भवति। अथवा अन्यत् वा वस्तु किमपि माशं माशं कृत्वा ददाति, अतः माशबीजं यावत् परिमाणयुक्तं भवति तावत् परिमाणयुक्तं सुवर्णादिकं किमपि ददाति इति भावः। सम्यक् कथयति। तर्हि माशं माशं ददाति, माशशः ददाति इति प्रकृते तदेव एकत्वविशिष्टवाचिनः इदम् उदाहरणं भवति। सम्यक्। अतः माशशः ददाति इत्युच्यते। अग्रिम उदाहरणे अन्यः कश्चन शब्दः परिमाणवाचकः स्वीक्रियमाणः वर्तते। प्रस्थशः ददाति इति। कथं विग्रहः तदुच्यते। प्रस्थं प्रस्थं ददाति इति विग्रहः। एवं रीत्या अत्र विग्रहः ज्ञेयः। एवं खलु। तर्हि प्रस्थ वीप्सा अस्ति एव। प्रस्थशः नाम सस्य ऋतुविसर्गे सति प्रस्थशः इति उदाहरणं तत्र सिद्धं भवति। एवं खलु। इदानीम् अग्रे अत्र काचित् पङ्क्तिः वर्तते। परिमाणशब्दा वृद्धावेकार्थः एव। तस्याः पङ्क्तेः अर्थः अवगन्तव्यः वर्तते। तदर्थं व्याख्या अनुसर्तव्या। कथम् अवतरणिकाम् उपस्थापयन् एतम् अग्रिमविचारं प्रवेशयन् अस्ति व्याख्याता। पश्यन्तु। ननु घटं घटं ददाति इत्यत्रापि घटशः ददाति इति स्यात्, परन्तु तथा प्रयोगः न भवति। घटं घटं ददाति इति एव वक्तव्यम्, अथवा घटौ ददाति अथवा घटान् ददाति इति वा वक्तव्यम्। कथयन्नस्ति इत्यत्रापि घटशः इति स्यात्। कुतः कथयति। घटशब्दस्यापि एकत्वविशिष्टार्थवाचकत्वात्। यथा परिमाणवाचकः शब्दः माश इति शब्दः, तस्य एकत्वविशिष्टार्थकत्वं भवति खलु। एवमेव प्रस्थ इति शब्दः वर्तते, तस्य एकत्वविशिष्टवाचित्वं भवति खलु। सम्यक्। तर्हि तद्वत् घटः अपि स्वीक्रियताम्। घटशब्दस्यापि एकत्वविशिष्टवाचकत्वं स्वीक्रियताम्। अतः घटं घटं ददाति, घटशः ददाति इत्यपि उदाह्रियताम्। एवं किल। कथयति। न च एकत्वविशिष्टस्य एव अर्थस्य वाचकः एकवचनशब्देन विवक्षितः। एवं खलु। तदेव कथयति। नाम एकत्वविशिष्टस्य एव अर्थस्य वाचकः एकशब्देन विवक्षितः इति। घटशब्दस्तु नैवम्। घटौ घटाः इत्यादौ द्वित्वबहुतविशिष्टवाचकत्वादिति वाच्यम्। एवं खलु। नाम एवं न वक्तव्यं। किं न वक्तव्यं नाम एकत्वविशिष्टस्य एव अर्थस्य वाचकः एकशब्देन विवक्षितः वर्तते। क्व तत्र सूत्रे। परन्तु घटशब्दः तथा न भवति। घटौ घटाः इत्यादयः तत्र दृश्यन्ते। तत्र द्वित्वबहुतविशिष्टवाचकत्वात् इति वाच्यम्। अग्रे अस्ति अत्र काचित् विप्रतिपत्तिः अन्या। नाम अयं पूर्वपक्षः पुनः सम्यक्तया एकवारम् इतोपि उक्त्वा अग्रिमां च विप्रतिपत्तिम् अत्र प्रकटय्य ततः परं सिद्धान्ते अत्र प्रवेष्टव्यं वर्तते। ततः समग्रापि स्पष्टता भविष्यति। एकत्वविशिष्टवाचकत्वं नाम अत्र किं विवक्षितं, कस्य विवक्षितम् इति अपि च।
एते सर्वेपि विषयाः अग्रिमे पाठे चर्चयिष्यन्ते। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकृते तद्धितेषु स्वार्थिकप्रकरणस्य अस्य अस्माकं क्रमे 13 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।